शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भेदा सरसिरुहसौभाग्यजननी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्बेतुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तव कर्णाकृष्णस्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति तन्नेत्रत्रितयमिदमीशानदयिते पुनः सृष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजस्तत्त्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैररुणधवलश्यामरुचिभिः न दक्षोणो गङ्गा तपनतनयेति ध्रुवममुम् त्रयाणां तीर्थानामुपनयति सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुस्सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाच्छातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिवृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तो ये नियतमनिमेषाशफरिकाः इयं च श्रीभद्रच्छदपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाद्राघीयस्याधरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यता वने वा हर्म्ये वा समकरनिपातो हिमकरः अरालं ते पालीयुगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकम् तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसन्धानधिषणाम् स्फुरद्गण्डा भोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम्
यमारुह्यत्रुह्यत्यवनिरतमर्केन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिरमृतलहरी कौशलहरीः पिबन्त्यः शर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशस्तु हिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितम् वहन्त्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितम् समृद्ध्या यत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायास्तव सुदति दन्तच्चदुरचेः प्रवक्ष्ये सादृश्यं जनयितु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलनरागादरुणितम् तुलामद्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबताम् चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्चिकदिया अविश्रान्तं प्रत्युर्गुणगणकथाम्रेडन जपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्चच्चविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैकवचिभिः निवृत्त्यैश्चण्डां शत्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातस्तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपधानं पशुपते त्वयारप्ते वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यै रफलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोलेन निभृतम् कराग्रेणास्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनो दत्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोर्मुखमुहुरवृन्तं गिरिसुते कथं कारं ब्रूमस्तव चिबुकमौपम्यरहितम्
भुजाश्लेषा नित्यं पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं स्वतः श्वेताकाला गुरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गलेरेकास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नाना विधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणालीमृद्वीनां तव भुजलतानां चतुसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः न केभ्यः सन्त्रस्यन् प्रथममतनादन्धकरिभो चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैर्नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमु मे कयाचिद्वा साम्यं भजतु कलयान्तकमलं यदि क्रीडा लक्ष्मीचरणतललाक्षारसचणम् समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः केदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्बः परिमृशति हस्तेन जडति अमूते वक्षोजावमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविदितवधूसङ्गरसिकौ कुमारावद्यापि विरधवदनक्रौञ्चदलनौ वहन्त्यम्बस्तं वेरमदनुजकुम्भप्रकृतिभिः समारप्तां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तः शबलितां प्रतापव्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः पयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानामजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीडेन वपुषा गभीरे तेनाभिसरसि कृतसङ्गो मनसि जः समुत्तस्तौ तस्मादचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत्
कालिन्दीतनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चिज्जननि तव यद्भाति तुदीयाम् विमर्धाधन्योन्यं कुचकलशयोरन्तरगतम् तनुभूतं व्योम प्रविशदिवनाभिं कुहरिणीम् तिरोगङ्गावर्तस्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतेर्लीलाकारं किमपि तपनाभिर्गिरिसुते बिलद्वारं सिद्धेर्गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्ते नारीतिलकशनकैस्तृट्यत इव चिरं ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्तास्ते नो भवतु कुशलं शैलतनये कुचौ सत्यस्विद्यत्तटघटितकूपासभिदुरौ कशन्थौ धूर्मूले कनककलशाभौ कलयत तव त्रातुं भङ्गाधलमिति वलग्नं तनुभुवा त्रिदानद्धं देवी त्रिवलिलवलीवल्लिभिरिवा गुरुत्वं विस्तारं क्षितिधरपथिः पार्वती निजा नितम्बादाचित्या त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बप्राग्भारः स्थगयति लघुत्वं नयति च करीन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामूरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणति कठिनाभ्यां गिरिसुते विदिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निशङ्गौ जङ्घेते विषमविशिखो भाडमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नकाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानो ददति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया देहि चरणौ ययोः पाद्यं पातः पशुपतिजटाजूटतटिनी ययोर्लाक्ष्मी लक्ष्मी ररुणहरिचूडामणिरुचिः नमो वाकं भ्रूमो नयनरमणीयाय पदयो स्तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रस्खलनमथ वैलक्षणमितं
ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तः शल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानी हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणां निशिचरमभागे च विशधौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं तद्भिः कठिनकवटीकर्परतुलां कथं वा बाहुभ्या उपयमनकाले पुरभिदा यथा दायान्यस्तं दृशदि दयमानेन मनसा न कैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिस्तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराघ्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः सच्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धुमनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहति अतस्तेषां शिक्षा सुभगमणिमञ्जीररणितच्चलादाचक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाय घटितकपटप्रच्छदपटः त्वदीयानां वासां प्रतिफलनरागारुणतया शरीरी शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अरालाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते वृषदुपलशोभाकुचतटे वृषं तन्मे मध्ये पृथुरुरतिजारोहविषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमति ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तथा हेते नीताः
शतमुखमुखः सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमध्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः पुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणद्रुहिणीमागमविदो हरेः पत्नीं पद्मां हरतः चरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिः सीममहिमा महामाया विश्वं भ्रमयति परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणि मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरितपत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितपशुपाशौ व्यतिकरः परानन्दाभिक्यं रसयति रसं तद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्क्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाभिस्तव जननि वाचं स्तुतिरियम्